नमो नमः। प्रतिदिनं संस्कृतं पार्ट 62। Did you study for the test? त्वं परीक्षार्थम् अपठः किम्? What is the first question? प्रथमः प्रश्नः कः अस्ति? Don't look at my answer paper. मम समाधानपत्रे मा पश्यतु. I am unable to remember this answer. अहम् एतत् समाधानं स्मर्तुं न शक्नोमि. How many questions are left? इतोपि कति प्रश्नाः सन्ति? I need more time. मम इतोपि किञ्चित् समयः आवश्यकः. Please give me one more minute. इतोपि एकं निमेषं ददातु कृपया. Thank you. धन्यवादः. Let us meet again. पुनर्मिलामः.